पादारविन्दशतकं महिम्नः पन्थानं मदनपरिपन्थिप्रणयिनी प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कतमः तथापि श्रीकाञ्ची विहृति रसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधिषु जल्पाकयति मां कलग्राही पौरन्धरपुरवनी पल्लवरुचां धृतप्राथं यानामरुणमहसामादिगुरुः समिन्धे बन्धूकस्तबकसह युद्ध्वा दिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानामरुणिमा मरालीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणं व्यतिकर सुरोद्यानतरवे तमस्काण्डप्रौढिप्रकटतिरस्कारपटवे जनोऽयं कामाक्ष्याः चरणनलिनाय स्पृहयते वहन्ती सैन्दूरीं सरणिमवनं रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्याः स्तनतटनिचोलुरानुणपटि विभान्ती कामाक्ष्याः पदनलिनकान्तिर्विजयते प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडावियति गृहमेधीहिमकरः ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्याः हृदयमपतन्त्रं विहरतां ययोः पीठायन्ते विबुधमुकुटीनां पटलिकाः ययोः सौधायन्ते स्वयमुदयभाजो भणितयः ययोर्दासायन्ते सरसिजभवाद्याश्चरणयोः तयोर्मे कामाक्ष्याः दिनमनुवरीवर्तु हृदयं नयन्ती सङ्कोचं सरसिजरुचिं दिक्परिसरे सृजन्ती लौहित्यं नखकिरणचन्द्रार्धखचिता कवीन्द्राणां हृत्कैः अवविकसनोद्योगजननी स्फुरन्ती कामाक्ष्याः चरणरुचिसन्ध्या विजयते विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनि स्मेरवदने वयस्यैव प्रोढा शिथिलयति या प्रेमकलह प्ररोहं कामाक्ष्याः चरणयुगली सा विजयते सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणिज्योतिररुणैः भृतं कान्त्यम्भोभिः विसृमरमरन्दैः सरसिजैः विधत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीं रजः संसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकसुलभम् अलभ्यं मन्दानां दधदपि सदा मन्दगतितां विधत्ते कामाक्ष्याः चरणयुगमाश्चर्यलहरीं जटालामञ्जीरस्फुरदरुण रत्नांशुनिकरैः निषीदन्ती मध्येन करुचि झरीगाङ्गभयसां जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं
तपश्चर्यां धत्ते तव चरण पाथोजयुगली तुलाकोटिद्वन्द्वक्वणितभनिता भीतिवचसोः विनम्रं कामाक्षी विसृमरमहः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मे ललितयोः पुनीयान्मूर्धानं पुरहर पुरन्ध्रीचरणयोः भवानि द्रुह्येतां भवनि बिडितेभ्यो मम मुहुः तमो व्योमोहेभ्यस्तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दुस्फुरणधरणार्धूर्जटिजटाः कुटीराशोणाङ्कं वहति वपुरेणाङ्ककलिका पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणास्तव शिवे कनं लब्धुं येषां निजशिरसि कामाक्षि नियतं वलन्तो व्यातन्वन्ति अहमहमिकां वासवमुखाः बलाकामालाभिर्नखरुचि मयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षी स्फुटदलितबन्धूकसुहृदः तडिल्लेखायन्ते तव चरण पाथोजकिरणाः सरागः सद्वेषः प्रसृमर सरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकं कथं कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षि प्रकटयति कैवल्यसरणिं जपालक्ष्मीशो नो जननि परमज्ञाननलिनी विकासव्यासङ्गो विफलितजगज्जाड्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षितरसा तमस्काण्डद्रोही तव चरण पाथोजरमणः नमस्कुर्मः प्रेङ्खन्मणिकटक नीलोत्फलमहः पयोधौरिङ्खद्भिर्नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलजलदोर्वानलशिखा वितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः शिवे पाशायेतामलधुनितमः कूपकुहरे दिनाधीशायेतां मम हृदयपाथोजविपिने नभो मासायेतां सरसकवितारीति सरिति त्वदीयौ कामाक्षि प्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैरधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्मद्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणं नमस्यासं सज्जन्नमुचिपरिपन्थिप्रणयिनी निसर्गप्रेङ्खोलत्कुरलकुलकालाहिषबले नखच्छाया दुग्धोदधिपयसि ते वै द्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुदुरित काकोलजनितं महान्तं सन्तापं मदनपरिपन्थिप्रियतमे क्षणात्ते कामाक्षि त्रिभुवनपरीतापहरणे पटीयां संलप्स्ये
पदकमलसेवामृतरसं ययोः सान्ध्यं रोचिः सततमरुणिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परितपति दृष्ट्वा नखरुचिं ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं मृदिं नः कामाक्ष्याः मनसि चरणौ तौ तनुमहे जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ गवेष्यं कामाक्षी ध्रुवमकृतकानां गिरिसुते गिरामैदं पर्यं तव चरण माहात्म्यगरिमा कृतस्नानं शास्त्रामृतसरति कामाक्षि नितरां दधानं वैशद्यं कलितरसमानन्दसुधया अलङ्कारं भूमेः मुनिजनमनश्चिन्मयमः पयोधेरन्तस्थं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भवतिमिर पूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षी प्रसृमरतमो वञ्चनचनः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतो वन्नखरुचि सम्पर्कि विबुध स्रवन्ती स्रोतो वत्पटुमुखरितं हंसकरवैः दिनारम्भश्रीवन्नियतमरुणच्छायसुभगं मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगं सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमकुटैः तटैर्निहाराद्रेरधिकमनुना योगिमनसा विभिन्ते सम्मोहं शिशिरयति भक्तान्नपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलं पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभमभिभूतैः सचकितैः प्रवालैरम्भोजैः अपि च वनवासौ व्रतदशाः सदैवारभ्यन्ते परिचरित नानाद्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमध्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगली सुराणामानन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिर्विस्मरतमः खण्डनतया पयोजश्रीद्वेषौ व्रतरततया त्वश्चरणयोः विलासः कामाक्षि प्रकटयति नैषाकरदशाम् सितिं नाकान्तीनां नखरजनुषां पादनलिन छवीनां शोणिं नातव जनति कामाक्षि नमने लभन्ते मन्दारग्रथितनवबन्धूककुसुम स्रजां सामीचीन्यं सुरपुर पुरन्ध्रीकचभराः नखश्रीसन्नद्धस्तबकनिचितस्वैश्च किरणैः पिशङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः सतां गम्यः शङ्के सकलफलदाता सुरतरुः
त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये स्फुरन्मध्ये शुद्धे नखकिरण दुग्धाब्धिपयसां वहन्नब्जं चक्रं दरमपि च लेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते वषट्कुर्वन्माञ्जीरजकलकलैः कर्मलहरी हवींषि प्रोद्दण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियां मनोवेद्यां मातस्तव चरणयज्वागिरिसुते महामन्त्रं किञ्चिन्मणिकटक नादैरिव जपन्ने क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदिते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षि प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं नखरुचिपटेनाङ्घ्रियुगली पुरन्ध्रीते मातः स्वयमभिसरत्येव हृदयम् दिनारम्भः सम्पन्नलिनविपिनानामभिनवः विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिनः चकास्तित्वत्पादस्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रथनपटुकामाक्षिपदवीं पदं ते पादङ्गीं परिकलयते पर्वतसुते शनैस्तीर्त्वा मोहां बुधिमथ समारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणीम् इव झटिति कामाक्षिचरणं पुरश्चर्याभिस्ते पुरमथन सीमन्ति निजनाः प्रचण्डार्तिक्षोभप्रमथनकृते प्रातिभसरित् प्रवाहप्रोद्दण्डीकरणजलदाय प्रणमतां प्रदीपाय प्रौढे भवतमसि कामाक्षिचरण प्रसादोन्मुख्याय स्पृहयति जनोऽयं जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणतिदरिद्रानसुषमा गुणोत्कर्षान्मञ्जी रजकलकलैस्तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगली जगद्रक्षादक्षानलिनरुचि शिक्षापठुतरा सुरैर्नम्या रम्या सततमपि गम्या बुधजनैः द्वयी लीलालोला श्रुतिषु सुरपालादिमुकुटी तटी सीमाधामा तव जननि कामाक्षिपदयोः गिरां दूरौ चौरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभव
ग्रहोन्मादौ पादौ मम मनसि कामाक्षि कलये अविश्रान्तं पङ्कं यदपि कलयन्यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दधदपि च गच्छन्न तुलतां गिरां मार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं सव्रीडं विपिनविवरे वेपयति या स्फुरल्लीलं बालातपमधिकबालं दधति या रुचिं सान्ध्यां वन्द्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरज्योत्स्नानारीतिं नखमनिरुचाहं समनसां वितन्वानः प्रीतिं विकचतरुणाम्भोरुहरुचिः प्रकाशश्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूडप्रियतमे नखाङ्कुरस्मेरद्युतिविमल गङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतममलमास्वाद्य नियतम् उदञ्चन्माञ्जीरस्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरताम् भवाम्भोधौ नौकां जडिमविपिने पावकशिखां प्रणम्रेन्द्रादीनामधिमुकुटमुत्तं सकलिकां जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्याः मनसि कलये पादयुगलीं परात्मप्राकाश्य प्रतिफलन चञ्चुः प्रणमतां मनोज्ञस्त्वत्पादो मणिमुकुरमुद्रां कलयते यदीयां कामाक्षी प्रकृतिमसृणाः शोधकदशां विधातुं चेष्टन्ते वलरिपु वधूतीकुचभराः।